कृष्णवृद्धेदातनाम् महेरनाय चक्षसे योव वा शिवतमा शिवम् रजस्तस्य भाजे ते अनः उशतीरिव मातरः तस्मा अरंगमा यस्य क्षयाय जिन्वता आपो जनयता च नः श्रीमहागणपतये नमः शुद्धोदकेन स्नापयामि भस्मम् अनादिशाश्वतम् शान्तम् चैतन्यम् च चिदङ्गं रुचपाकारंगारणं त्र्यम्बकं यजामहे सुगन्धिं सुगन्धिकमिवन्दनान् मृत्युर्मुक्षी यमामृता श्रीमहागणपतये नमः वस्वं परिकल्पयामि गन्धं परमानन्दसौरभ्या परिपूर्णदिगन्तरं गृहाणप्रमं गन्धं कृपया परमेश्वरा गन्धद्वारां दुरादर्शुष्टां करीशिनीं सर्वभूतानां तामिवोपये श्रियं श्रीमहागुणपतये नमः दिव्यपरिमलगन्धान् धारयामि अक्षताः अक्षतान् दबलान् दिव्याञ्चलतण्डुलमिश्रितान् अर्पयामि महाभक्त्या गृहाण परमेश्वराम् आयने ते परायने दूर्वारोन्तु तो पुष्पिने रदाश्च पुंडरे गाने समुद्रस्य गृहाय इमे श्री महागणपतये नमः महा। अच्छा।

नमो पूजा परिष्कामे एकवेदनम शिवार्पणम मूलतो ब्रह्मरूपाय पद्यतो विष्णुरूपिणे अग्रद शिवरूपाय एकवेदनम शिवार्पणम श्री महागणपतये नमो नमः इन्नवत्राणि समर्पयामि पुष्पाणि श्री यमणगंभूतं नाना बहुमन विदमं आनंदलहर पुष्पं प्रियदातम उत्तमम्

और जो सद्गुणों से रम्यो और मार्गों से जोई तत्व और व्यम व्यम पूर्व महा श्री महाव्रतेन वहा जो महाग्रा प्रयामि ते नमः अप्रकायो देव धर्म चंद्र महादायेंद्र गुरु निमोस्तुते वहाय कल्पतरु सुन्नवा हरिआलो को पदन सुमीरे ओरे

प्रकृष्टभावनाय्या प्रकृष्टप्रसिद्धये प्रदक्षिणं कुरु ईशा प्रसिद्धनायका सर्वार्थसाधनोपाय्या सर्वैश्वर्यप्रदायिका समस्तावत्प्रति कारपालचन्द्राहिते नमः श्रीमहागणपतये नमः इति नमस्कारान् समर्पयामि प्रार्थना வக்கியசூரியே சுந்தர்வதே நமர்ப்பேன்தேவின் பிரதமய்தேற்ற பூர்வே சையா சந்தித்தேவா यथा दृष्टावयो मे शोभुणात् परागुणानि च श्रीमहागणपतिपूजाभि अथश्रीगुरुप्रवाध्यायेन महाभिषेकः ध्यानम् शान्तं पद्मासनस्तं शीतलमकुटं पञ्चवक्त्रं त्रिणेत्रं शोरं वज्रं च खड्गं परशुमभयदं दक्षभागे भवन्तम् साकं पाशं चघण्टां प्रणय उत अहं सामूयं मामभाग्ये प्राणालङ्कारदित्वं फटिकमणिभं पार्वतीशं नमामि श्रीकलमेश्वराय नमः ध्यायामि ध्यानं समर्पयामि अभिमुखीकरणम् आदेतर्मरुतां सम्नमे मानस्सु सूर्यस्य सन्दृशो योता

ீ கணேரா நான் ஸமர்ப்பமே தோடஷோ